श्रीगणेशाय नमः। अथ श्री शिवमङ्गलस्तोत्रम्। मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः। मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम्। यन्मङ्गलं कुमारस्य गिरिजाकल्पयत्पुरा। तारकं जेतुकामस्य तन्मे भवतु मङ्गलम्। मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः। मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलं। गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले। पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम्। त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं। भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम्। ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम्। हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशो द्वाहे तन्मे भवतु मङ्गलम्। यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला। तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम्। श्रीसाम्ब सदाशिवार्पणमस्तु। मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः। मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम्। यन्मङ्गलं कुमारस्य गिरिजाकल्पयत्पुरा। तारकं जेतुकामस्य तन्मे भवतु मङ्गलम्। मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः। मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलं। गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले। पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम्। त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं। भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम्। ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम्। हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशो द्वाहे तन्मे भवतु मङ्गलम्। यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला। तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम्। श्रीसाम्ब सदाशिवार्पणमस्तु। मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः। मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम्। यन्मङ्गलं कुमारस्य गिरिजाकल्पयत्पुरा। तारकं जेतुकामस्य तन्मे भवतु मङ्गलम्। मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः। मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलं। गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले। पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम्। त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं। भवान्या यत्कृतं भर्तुस्तन्मे
तन्मे भवतु मङ्गलम्। ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम्। हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम्। यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम्। श्रीसाम्ब सदाशिवार्पणमस्तु। मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम्। यन्मङ्गलं कुमारस्य गिरिजाकल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम्। मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलं। गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम्। त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम्। ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम्। हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम्। यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम्। श्रीसाम्ब सदाशिवार्पणमस्तु। मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम्। यन्मङ्गलं कुमारस्य गिरिजाकल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम्। मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलं। गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम्। त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम्। ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम्। हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम्। यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम्। श्रीसाम्ब सदाशिवार्पणमस्तु। मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम्। यन्मङ्गलं कुमारस्य गिरिजाकल्पयत्पुरा तारकं जेतुकामस्य
तन्मे भवतु मङ्गलम्। मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलं। गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम्। त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम्। ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम्। हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशो द्वाहे तन्मे भवतु मङ्गलम्। यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम्। श्रीसाम्ब सदाशिवार्पणमस्तु। मङ्गलं भगवान् शम्भुर्मङ्गलं पुरशासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम्। यन्मङ्गलं कुमारस्य गिरिजाकल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम्। मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलं। गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम्। त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम्। ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम्। हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशो द्वाहे तन्मे भवतु मङ्गलम्। यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम्। श्रीसाम्ब सदाशिवार्पणमस्तु। मङ्गलं भगवान् शम्भुर्मङ्गलं पुरशासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम्। यन्मङ्गलं कुमारस्य गिरिजाकल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम्। मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलं। गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम्। त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम्। ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम्। हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशो द्वाहे तन्मे भवतु मङ्गलम्। यः शिवो नाम रूपाभ्यां
या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलां श्रीसाम्ब सदाशिवार्पणमस्तु। मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलं यन्मङ्गलं कुमारस्य गिरिजाकल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलं मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलं गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलं त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम् ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशो द्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलं श्रीसाम्ब सदाशिवार्पणमस्तु। मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलं यन्मङ्गलं कुमारस्य गिरिजाकल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलं मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलं गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलं त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम् ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशो द्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलं श्रीसाम्ब सदाशिवार्पणमस्तु। मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलं यन्मङ्गलं कुमारस्य गिरिजाकल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलं मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलं गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलं त्रिपुरं हन्तु कामस्य
दिधक्षोरन्धकासुरां भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम् ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशो द्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम् श्रीसाम्ब सदाशिवार्पणमस्तु मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम् यन्मङ्गलं कुमारस्य गिरिजाकल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलं गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरां भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम् ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशो द्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम् श्रीसाम्ब सदाशिवार्पणमस्तु मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलं यन्मङ्गलं कुमारस्य गिरिजाकल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलं गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरां भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम् ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशो द्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम् श्रीसाम्ब सदाशिवार्पणमस्तु मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलं यन्मङ्गलं कुमारस्य
गिरिजा कल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलं गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम् ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशो द्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम् श्रीसाम्ब सदाशिवार्पणमस्तु मङ्गलं भगवान् शम्भुर्मङ्गलं पुरशासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलं यन्मङ्गलं कुमारस्य गिरिजा कल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलं मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलं गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम् ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशो द्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम् श्रीसाम्ब सदाशिवार्पणमस्तु मङ्गलं भगवान् शम्भुर्मङ्गलं पुरशासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलं यन्मङ्गलं कुमारस्य गिरिजा कल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलं गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम् ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशो द्वाहे
तन्मे भवतु मङ्गलम्। यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम्। श्रीसाम्ब सदाशिवार्पणमस्तु। मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम्। यन्मङ्गलं कुमारस्य गिरिजाकल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम्। मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलं। गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम्। त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम्। ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम्। हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम्। यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम्। श्रीसाम्ब सदाशिवार्पणमस्तु। मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम्। यन्मङ्गलं कुमारस्य गिरिजाकल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम्। मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलं। गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम्। त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम्। ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम्। हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम्। यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम्। श्रीसाम्ब सदाशिवार्पणमस्तु। मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम्। यन्मङ्गलं कुमारस्य गिरिजाकल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम्। मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलं। गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे
तन्मे भवतु मङ्गलम् त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम् ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशो द्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम् श्रीसाम्ब सदाशिवार्पणमस्तु मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलं यन्मङ्गलं कुमारस्य गिरिजाकल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलं गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम् ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशो द्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम् श्रीसाम्ब सदाशिवार्पणमस्तु मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलं यन्मङ्गलं कुमारस्य गिरिजाकल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलं गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम् ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशो द्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम् श्रीसाम्ब सदाशिवार्पणमस्तु।